पुंडरीकाक्षः पुनातु पुंडरीकाक्षः पुनातु हरे ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूर्वा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु मरुतः पुष्पाणि समर्पयामि महाविहारे ओम नमस्ते रुद्रमन्यवहुतो कलिकवे नमः बाहुभ्यामुदते नमः याते रुद्रशिवा धरो देवविद्या सर्वं मम देवदेवा हरि ओम यज्ञेन यज्ञमययन्त देवा प्रथमान्यासन्नो देहनाकं महिमानः सचन्दयत पूर्वे साध्याः सन्ति देवा